नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद् भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः चतुर्थः श्लोकः अहमत्र पठामि। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। अथ श्लोकस्य पदच्छेदः। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकम् अपि आस्थितः सम्यक् उभयोः विन्दते फलम्। अनन्तरं श्लोकस्य अन्वयः। सांख्ययोगौ पृथक् बालाः प्रवदन्ति पण्डिताः न प्रवदन्ति एकम् अपि सम्यक् आस्थितः उभयोः फलं विन्दते। अन्ते श्लोकस्य सारांशश्च। कर्मसन्न्यासः कर्मयोगश्च पृथक् पृथक् भवतीति अज्ञानिनः प्रकर्षेण वदन्ति, ज्ञानिनः पण्डिताः न वदन्ति च। अनयोः एकमपि अधीतवान् नरः सांख्ययोगयोः फलम् अनुभवति इति श्लोकस्य सारांशः। धन्यवादः।